नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं चतुर्विंशः सर्गः। सुग्रीवताराश्वासनं तां त्वश्रुवेगेन दुरासदेन त्वपिप्लुतां शोकमहार्णवेन पश्यंस्तथा वाल्यनुजस्तरस्वि भ्रातुर्वदेनाप्रतिमेन तेपे सबाष्पपूर्णेन मुखेन वीक्ष्य क्षणेन निर्विन्नमना मनस्वि जगाम रामस्य शनैः समीपं वृद्ध्यैर्वृतः सम्परिदूयमानः सतं समासाद्य गृहीतचापम् उदात्तमाशीविषतुल्यबाणं यशस्विनं लक्षणलक्षिताङ्गम् अवस्थितं राघवमित्युवाच। यथा प्रतिज्ञातमिदं नरेन्द्र कृतं त्वया दृष्टफलं च कर्म ममाद्य भोगेषु नरेन्द्रपुत्र मनोनिवृत्तं सह जीवितेन अस्यां महिष्यां तु भृशं रुदत्यां पुरे च विक्रोशति दुःखतप्ते हतेऽग्रजे संशयिते गते च न रामराज्ये रमते मनो मे। क्रोधात् अमर्षादधिविप्रदर्शात् भ्रातुर्वधो मेनुमदः पुरस्तात् हते त्विदानीं हरियूतपेऽस्मिन् सुतीव्रमिक्ष्वाकुकुमारतप्ये श्रेयोद्यमन्ये मम शैलमुखे तस्मिन्निवासच्चिरमृष्यमूके यथा तथा वर्तयत स्ववृत्त्या नेमं निहत्य त्रिदिवस्य लाभः न त्वां जिगांसामि चरेति यन्मां मयं महात्मा मदिमानुवाच। तस्यैव तद्रामवचोऽनुरूपम् इदं पुनः कर्म च मेऽनुरूपं भ्राता कथं नाम महागुणस्य भ्रातुर्वधं राघव रोचयेत राज्यस्य दुःखस्य च वीरसारं न चिन्तयन् कामपुरस्कृतः सन् वधो हि मे मतो नासीत् स्वमाहात्म्याव्यतिक्रमात् ममासीत् बुद्धिदौरात्म्यात् प्राणहारी व्यतिक्रमः द्रुमशाखावभग्नोऽहं मुहूर्तं परिनिष्टनन् सान्त्वयित्वा त्वनेनोक्तः नः पुनः कर्तुमर्हसि भ्रातृद्वं आर्यभावच्च धर्मच्चानेन रक्षितः मया क्रोधच्च कामच्च कपित्वं च प्रदर्शितम् अचिन्तनीयं परिवर्जनीयम् अनीप्सनीयं स्वनवेक्षणीयं प्राप्तोऽस्मि पाप्मानमिमं वयस्य भ्रातुर्वधाद्वाष्ट्रवधादिवेन्द्रः पाप्मानम् इन्द्रस्य महीजलं च वृक्षाच्च कामं जगृगुस्त्रियच्च को नाम पाप्मानमिमं क्षमेत शाखामृगस्य प्रतिपत्तुमिच्छन् नार्हामि सम्मानमिमं प्रजानां न यौवराज्यं कुत एव राज्यम् अधर्मयुक्तं कुलनाशयुक्तं एवं विधं राघव कर्म कृत्वा पापस्य कर्तास्मि विगर्हितस्य शूद्रस्य लोकापकृतस्य चैव शोको महान् मामभिवर्ततेयं वृष्टेर्यदा निम्नमिवाम्बुवेगः सोदर्यगाधा परगाद्रवालः सन्तापहस्ताक्षिशिरो विषाणः येनो मयो मामभिहन्ति हस्ति दृप्तो नदीकूलमिव प्रवृद्धः अंहोपदेतं निर्वराविषह्यं निवर्तते मे हृदि साधुवृत्तं विवर्णमग्नौ परितप्यमानं किट्टं यथा राघवजातरूपम् महाबलानां हरियूतपानाम् इतं कुलं राघवमन्निमित्तम् अस्यागतस्यापि च शोकतापात् अर्थस्थितप्राणमितीव मन्ये सुतः सुलभ्यः सुजनः सुवश्यः कुतः सुपुत्र सदृशोऽङ्गदेन न चाभिविद्येद सवीरदेशः यस्मिन् भवेत् सोदरसन्निकर्षः
यद्यङ्गतो वीरवराद्य जीवेच्च माता परिपालनार्थं विना तु पुत्रं परितापदीना तारा न जीवेदिति निश्चितं मे सोऽहं प्रवेक्ष्यां यदि दीप्तमग्निं भ्रात्रा च पुत्रेण च सख्यमिच्छन् इमे विचेष्यन्ति हरिप्रवीराः सीतां निदेशे तव वर्तमानाः कृष्णं तु ते सेक्ष्यदि कार्यमेतद् मय्यप्रतीते मनुजेन्द्रपुत्र कुलस्य हन्तारमजीवनार्हं रामानुजानीहि कृतागसं माम् इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचो वाल्यनुजस्य तस्य सञ्जातबाष्पः परवीरहन्ता रामो मुहूर्तं विमना बभूव तस्मिन् क्षणे भीष्ममवेक्ष्यमानः क्षितिक्षमावान् भुवनस्य गोप्ता रामो रुदन्तीं व्यसने निमग्नां समुत्सुकः सोददर्श ताराम् तां चारुनेत्रां कपिसिंहनाथं पतिं समाश्लिष्य तदाशयानाम् उत्थापयामासुरदीनसत्त्वां मन्त्रिप्रधाना कपिवीरपत्नीं सा विस्फुरन्ती परिरभ्यमाना बर्दुशकाशादपनीयमाना ददर्श रामं शरचापपाणिं स्वतेजसा सूर्यमिव ज्वलन्तं सुसंवृतं पार्थिवलक्षणैश्च तं चारुनेत्रं मृगशाभनेत्रा अदृष्टपूर्वं पुरुषप्रधानम् अयं स काकुत्स्थ इति प्रजज्ञे तस्येन्द्रकल्पस्य दुरासदस्य महानुभावस्य समीपमार्या आर्तादितूर्णं व्यसनाभिपन्ना जगामतारा परिविह्वलन्ति सा तं समासाद्य विशुद्धसत्त्वा शोकेन सम्भ्रान्तशरीरभावा मनस्विनी वाक्यमुवाच तारा रामं रणोत्कर्षणलब्धलक्ष्यं त्वमप्रमेयच्च दुरासदच्च जितेन्द्रियच्चोत्तमधार्मिकच्च अक्षय्यकीर्तिच्च विचक्षणच्च क्षितिक्षमावाङ्क्षदजोपमाक्षकं त्वमात्तबाणासनबाणपाणिः महाबलः संहननोपपन्नः मनुष्यदेहाभ्युदयं विहाय दिव्येन देहाभ्युदयेन युक्तः येनैकबाणेन हतप्रियो मे तेनैव मां त्वं जहिसायकेन हता गमिष्यामि समीपमस्य न मामृते राम रमेत बालीं स्वर्गे बिभत्मामलपत्रनेत्रः समेत्य सम्प्रेक्ष्य च मामपश्यन् नह्ये च उच्चावचताम्रचूडाः विचित्रवेषाप्सरसो भजिष्यन् स्वर्गेऽभिशोकं च विवर्णतां च मया विना प्राप्स्यति वीरवाली रम्ये नगेन्द्रस्य तटावकाशे विदेहकन्यारहितो यथा त्वं वेद्ययावद्वनिता विहीनः प्राप्नोति दुःखं पुरुषः कुमारः तत्त्वं प्रजानञ्जहि मां न वाली दुःखं ममादर्शनजं भजेत यच्चाभिमन्येत भवान् महात्मा श्रीगाददोषो न भवेत्तु मह्यम् आत्मेयमस्येदि च मां जहित्वं न स्त्रीवदस्यान्मनुजेन्द्रपुत्र शास्त्रप्रयोगाद् विविधाच्च वेदात् आत्मा ह्यनन्यः पुरुषस्य ताराः दारप्रदानन्न हि दानमन्यन् प्रदृश्यते ज्ञानवतां हि लोके त्वं चापि मां तस्य मम प्रियस्य प्रदास्यसे धर्ममवेक्ष्य वीर अनेन दानेन न लप्स्यसे त्वम् अधर्मयोगं मम वीरगादात् आर्तामनादामवनीयमानाम् एवं विदामर्हसि मां निहन्तुम् अहं हि मादङ्गविलासगामिना प्लवङ्गमानामृषभेन धीमता विनावरार्होत्तमहेममालिना चिरं न शक्ष्यामि नरेन्द्र जीवितुम् इत्येवमुक्तस्तु विभुर्महात्मा तारां समाश्वास्य हितं बभाषे मा वीरभार्ये विमतिं कुरुष्व लोको हि सर्वो विहितो विधात्रा
तं चैव सर्वं सुखदुःखयोगं लोको ब्रवीत्तेन कृतं विधात्रा त्रयो हि लोका विहितं विधानं नातिक्रमन्ते वशगाहि तस्य प्रीतिं परां प्राप्स्यसि तां तदैव पुत्रस्तु ते प्राप्स्यति यौवराज्यं दात्रा विधानं विहितं तदैव न शूरपत्न्यः परिदेवयन्ति आश्वासिता तेन तु राघवेन प्रभावयुक्तेन परन्तपेन सा वीरपत्नी ध्वनतामुखेन सुवेशरूपा विररामतारा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवताराश्वासनं नाम चतुर्विंशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।